इंद्रकृत श्रीकृष्णस्तोत्रम् अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयम् अनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमणेन च शुक्लतेजस्वरूपं च सत्ये सत्यस्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापारे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं दन्तैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचित् निर्जनेरण्ये राधावक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कबरीभारं कुर्वन्तं कुत्रचित् वने कुत्रचित् राधिकापादे दन्तवन्तमलक्तकं राधाचर्वितताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद् राधां पश्यन्तीं वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचित् राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धूतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवाङ्गणं व्याहरन्तं कुत्रचित् बालकैः सह कालीयमूर्ध्निपादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचित् बालकैः सह स्तुत्वा शक्रस्तवेन्द्रेण प्रणनां हरिं भिया पुरा दत्तेन गुरुणा रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्र कवचं सर्वलक्षणं दत्तम् एतत् कुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तो गुरवे अङ्गिरसा मुने इदम् इन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् यः प्राप्य दृढां भक्तिम् अन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्तपुराणे श्रीकृष्णजन्मखण्डे इन्द्रकृतं श्रीकृष्णस्तोत्रं सम्पूर्णम्।